गंगातरंगरमणीय जटाकलापौ गौरी निरंतर विभूषित वामभागम् नारायण प्रिय मनंगमदापहारौ वाराणसी पुरपतिं भज विश्वनाथम् वाचामगोचरमनेक गुणस्वरूपौ वागीश विष्णुसुरसेवित पादपीठम् वामेन विग्रहवरेण कणत्रवन्तौ वाराणसी पुरपतिं भज विश्वनाथम् भूताधिपं भुजगभूषणभूषिताङ्गम् व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसी पुरपतिं भज विश्वनाथम् सीतांशुशोभितकिरीटविराजमानम् हालेक्षणानलविशोषितपञ्चबाणम् नागाधिपारचितभासुरकर्णपूरम् वाराणसी पुरपतिं भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजाना नागान्तकं दनुजपुङ्गवपन्नगानाम् दावानलं मरणशोकजराटवीनाम् वाराणसी पुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपिराजितमप्रमेयम् नागात्मकं सकलनिष्कळमात्मरूपम् वाराणसी पुरपतिं भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दा उपेरतिं च सुनिवार्य मनस्समाधौ आदाय हृत्कमलमध्यगतं प्रदेशम् वाराणसी पुरपतिं भज विश्वनाथम् रागादिदोषरहित स्वजनानुरागम् वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यशुभगं करणाभिरामम् वाराणसी पुरपतिं भज विश्वनाथम् वाराणसी पुरपतेस्तवनं शिवस्य व्यासोक्तमष्टकमिदं पठिता मनुष्याः विद्यां श्रियं विपुलसौख्यमनौतकीर्तिम् सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथाष्टकमिदं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते गंगातरंगरमणीय जटाकलापौ गौरी निरंतर विभूषित वामभागम् नारायण प्रिय मनंगमदापहारौ वाराणसी पुरपतिं भज विश्वनाथम् वाचामगोचरमनेक गुणस्वरूपौ वागीश विष्णुसुरसेवित पादपीठम् वामेन विग्रहवरेण कणत्रवन्तौ वाराणसी पुरपतिं भज विश्वनाथम् भूताधिपं भुजगभूषणभूषिताङ्गम् व्याघ्राजिनाम्बरधरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणसी पुरपतिं
भज विश्वनाथम् सीतांशुशोभितकिरीटविराजमानम् हालेक्षणानलविशोषितपञ्चबाणम् नागाधिपारचितभासुरकर्णपूरम् वाराणसीपुरपतिं भज विश्वनाथम् पञ्चाननं दुरितमत्तमतङ्गजाना नागान्तकं दनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीनां वाराणसीपुरपतिं भज विश्वनाथम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपि राजितमप्रमेयम् नागात्मकं सकलनिष्कळमात्मरूपम् वाराणसीपुरपतिं भज विश्वनाथम् आशां विहाय परिहृत्य परस्य निन्दा उपेरतिं च सुनिवार्य मनस्समाधौ आदाय हृत्कमलमध्यगतं प्रदेशम् वाराणसीपुरपतिं भज विश्वनाथम् रागादिदोषरहितस्वजनानुरागम् वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यशुभगं करणाभिरामम् वाराणसीपुरपतिं भज विश्वनाथम् वाराणसीपुरपतेस्तवनं शिवस्य व्यासोक्तमष्टकमिदं पठिता मनुष्याः विद्यां श्रियं विपुलसौख्यमनौतकीर्तिम् सम्प्राप्य देहविलये लभते च मोक्षम् विश्वनाथाष्टकमिदं यः पठेच्छिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते खड़ा करके नमोगा लो तुम लोग जगह